एतावता अन्यथाख्यातिरेव नास्ति इति प्राभाकरमतानुसारेण पूर्वपक्षः सविस्तरं प्रस्तुतः। इतः परम् अन्यथाख्यातिरस्ति इति नैयायिकसिद्धान्तानुसारेण साधयितुम् आरभते। सिद्धान्तस्तु सत्यस्थले प्रवृत्तिमात्रं प्रति इष्टपुरोवर्तिज्ञाने हेतुतया व्यवस्थिते अतिप्रसङ्गवारणार्थं विषयतया वैशिष्ट्यमेव कारणतावच्छेदं कल्प्यते लाघवात्। सत्यरहितस्थले या प्रवृत्तिर्वर्तते तादृशप्रवृत्तिं प्रति किं कारणम् इति आलोचने कृते इष्टपुरोवर्तिज्ञानं कारणं, पुरोवर्तिविशेषिक इष्टप्रकारज्ञानं कारणम् इति निश्चितं। पुरोवर्तिविशेषिक इष्टं रहितप्रकारज्ञानं कारणमिति निश्चिते सति अन्यत्रापि पुरोवर्तिविशेषिक इष्टप्रकारज्ञानमेव हेतुः इति वक्तव्यं। कुतः इत्युक्ते अतिप्रसङ्गवारणार्थं नाम भेदग्रहकाले प्रवृत्तिवारणाय इदं न रजतं न रजतम् इति भेदग्रहकाले प्रवृत्तिवारणार्थम् इदं रजतमिति विशिष्टज्ञानमेव कारणम् इति वक्तव्यम्। इदानीं प्राभाकर अन्यत्र नाम इदानीं भ्रमस्थले सत्यस्थले पुरोवर्तिविशेषिक इष्टतावच्छेदकरहितत्वप्रकारज्ञानं कारणमिति निश्चिते सति अन्यत्र भ्रमस्थलेपि पुरोवर्तिविशेषिक रहितत्वप्रकारज्ञानमेव कारणमिति भ्रमस्थलेपि वक्तव्यम्। प्राभाकराः किं वदन्ति, भेदग्रहकाले प्रवृत्तिवारणार्थं भेद अग्रहः कारणमिति ते वदन्ति। तादृशभेदग्रहकाले प्रवृत्तिवारणार्थमेव अस्माभिः इष्टतावच्छेदकप्रकारज्ञानं कारणमिति उच्यते। विषयतया वैशिष्ट्यं कारणतावच्छेदकम्। अदावद् रजतवैशिष्ट्यं विषयतासम्बन्धेन रजतवैशिष्ट्यं कारणतावच्छेदकम् इति वक्तव्यम्। रजतविशिष्टत्वं कुत्र अन्यते? ज्ञाने अन्यते। इदानीं रजतविशिष्टत्वं विषयतासम्बन्धेन रजतविशिष्टत्वं कारणतावच्छेदकम् इति कल्प्यते। अनेन विषकलितज्ञानवारणं कथं भवति इति आलोचयामि। तन्मतेपि रजतस्मरणस्यापि विषयतया रजतवैशिष्ट्यमस्ति। अतः विषयतया रजतवैशिष्ट्यं कारणतावच्छेदकमिति तेनापि अङ्गीकृतमेव। अतः पुरोवर्तिविशेषिकत्वे सति पुरोवर्तिज्ञाननिष्ठा या कारणता तस्याम् अवच्छेदकं वैशिष्ट्यं भवतु। ज्ञाननिष्ठायां कारणतायां विषयतासम्बन्धेन रजतवैशिष्ट्यम् अवच्छेदकम् इति वक्तव्यं। लाघवात् अत्र लाघवं नाम कारणतावच्छेदक अत्र लिखितं शरीरलाघवं पुरोवर्तित्वावच्छिन्ने रजतत्वविशिष्टत्वं विषयतासम्बन्धेन रजतत्वविशिष्टत्वमेव कारणतावच्छेदकम् इति वक्तव्यं। व्याख्याने एवं लिखितं युक्त एव कारणे अवच्छेदकान्तरकल्पने लाघवं कल्पनीये तत्र कारणतावच्छेदकान्तरकल्पने गौरवम् इत्यर्थः। कारणतावच्छेदक शरीरलाघवादित्यर्थः। अभिनमन्द्र तन्मते स्वतन्त्रोवस्थित रजतत्वावच्छिन्न भेदाग्रहः कारणमिति उक्तं किल। स्वतन्त्रोवस्थित रजतत्वावच्छिन्न भेदाग्रहत्वापेक्षया विषयतासम्बन्धेन रजतत्ववैशिष्ट्यस्य कारणतावच्छेदकत्वे लाघवं शरीरलाघवमस्ति। अन्यच्च
कारणतः ग्रहसमये ज्ञानवित्तिवेद्यतया शीघ्रोपस्थितिकत्वाच्च अत्र ज्ञानवित्तिर्नाम ज्ञानविषयकज्ञानम् अनुव्यवसायः अत्र कारणतः ग्रहसमये नाम प्रवृत्त्युत्पत्ति अनन्तरं प्रवृत्तेः किं कारणम् इति कारणतः ग्रहकाले उपस्थितं किं भवति इत्युक्ते ज्ञानवित्तिवेद्यतया इदं विषयतया वैशिष्ट्यम् उपस्थितं भवति इत्यर्थः। इदं ज्ञानं कारणमिति ग्रहकाले अनुव्यवसायवेद्यत्वं वर्तते कस्य विशिष्टज्ञानस्य अनुव्यवसायवेद्यत्वम् अस्ति। अतः प्रवृत्ति उत्पाद अनन्तरं शीघ्रोपस्थितिकत्वम् अस्ति। किं कारणमिति कारणतः ग्रहकाले उपस्थितिकत्वात् इदमेव कारणतावच्छेदकम् रजतत्वविशिष्टज्ञानं कारणमिति कथ्यते चेत् रजतत्वं शीघ्रोपस्थितिकं अनुव्यवसायः रजतया जानामीति अनुव्यवसायः भवति। अतः अनुव्यवसाय अनन्तरम् अनुव्यवसायानुसारेण रजतत्वविशिष्टज्ञानमेव कारणमिति कल्प्यते। तदा कल्पने बाधकाभावः च न तु स्वतन्त्रोपस्थित इष्टभेदाग्रहः कारणं तदा तादृशभेदाग्रहत्वं च कारणतावच्छेदकं गौरवं शरीरगौरवं वर्तते। कल्पनीय उपस्थितिकत्वाच्च कल्पनीय नाम कारणताग्रहकाले एतादृशभेदाग्रहत्वस्य उपस्थितिः कल्पनीया भवति। तत्तु विशिष्टज्ञानं तु ज्ञानवित्तिवेद्यतया उपस्थितं वर्तते विशिष्टज्ञानत्वम्। एतादृशभेदाग्रहस्तु कल्पनीयः उपस्थितः अनुव्यवसायेन व्यवसायः उपस्थाप्यते भेदाग्रहस्तु तथा न तथा नास्ति। तदेव कल्पनीय उपस्थितिकत्वाच्च भेदाग्रहत्वस्य उपस्थितिकत्वं कस्य कारणस्य भेदाग्रहे उपस्थिते किल तस्य भेदाग्रहत्वं कारणतावच्छेदकमिति कल्पनीयम्। अत्र तु भेदाग्रहस्य उपस्थितिः कल्पनीया भवति। अत्र तु अनुव्यवसायेन विशिष्टज्ञानम् उपस्थितमस्ति। उपस्थिते विद्यमानस्य धर्मस्य कारणतावच्छेदकत्वकल्पनापेक्षया अनुपस्थितवर्तिधर्मस्य कारणतावच्छेदकत्वे गौरवमिति। विशिष्टज्ञानेपि हेतुत्वेन आवश्यकत्वात् भेदाग्रहे एव हेतुरिति चेत् तेन उक्तं खलु विशिष्टज्ञानं प्रति भेदाग्रहः कारणमिति भवता उक्तमेव। तत्र भेदाग्रहत्वस्य कारणतावच्छेदकत्वमपि भवति विशिष्टज्ञानं प्रति स्वीकृतमेव। तदेव प्रवृत्तिं प्रत्यपि कारणतावच्छेदकं भवतु इति चेन्न विशिष्टज्ञाने तद्धेतुत्वस्य तत्कल्पनोत्तरकल्पित्वेन अर्थात् विशिष्टज्ञानिनं विशिष्टज्ञानं प्रति इत्यर्थः। विशिष्टज्ञानं प्रति भेदाग्रहस्य हेतुत्वं कदा भवति इत्युक्ते विशिष्टज्ञाने सिद्धे सति एतादृशविशिष्टज्ञानं प्रति भेदाग्रहः कारणमिति वक्तव्यम्। अतः विशिष्टज्ञानकल्पना उत्तरकाले एव किल तद्धेतुत्वं कल्पनीयम्। प्रवृत्तिकारणता ग्रहसमये तदनुपस्थिते अग्रहसमये पाठनं भवति। तत्र किं वर्तते प्रवृत्ति इदानीं प्रवृत्तेः किं कारणमिति कारणता ग्रहकासमये इत्येव ग्रहकाले इति वर्तते। इदानीं प्रवृत्तिकारणता अग्रहकाले इति पाठं गृहीत्वा अयं किं भवति प्रवृत्तिकारणत्वग्रहात् पूर्वक्षणे इति इदं प्रवृत्तिकारणम् इति प्रवृत्तिकारणत्वग्रहात् पूर्वक्षणे यदि तत्र विशिष्टज्ञानं प्रति
विशिष्टज्ञानं न कारणमिति उपस्थितिर्न भवति। तदेव तद्धेतुत्वस्य तत्कल्प विशिष्टज्ञानं प्रति भेदाग्रहेतुत्वस्य तत्कल्पम् कल्पनीयत्वेन प्रवृत्तिकारणता अग्रहसमये नाम तत्र विशिष्टज्ञानात्राक्षणे भेदाग्रहसमये विशिष्टज्ञानस्य उपस्थितिर्नास्ति। विशिष्टज्ञानं कारणमिति नास्ति। परन्तु अत्र तु एतद्व्याख्यानमस्ति विशिष्टज्ञाने इति सत्यप्रवृत्तिस्थले विशिष्टज्ञानहेतुत्वेन भेदाग्रहकल्पनस्य तत्र विशिष्टज्ञानकल्पनोत्तरकालीनत्वेन प्रथमोपस्थितमात्रे एव विशिष्टज्ञाने प्रवृत्तिकारणताग्रहसमये भेदाग्रहस्य अनुपस्थितेः एवं प्रथमोपस्थितस्य विशिष्टज्ञानस्य कारणत्वे गृहीते सति तदानीम् अनुपस्थितस्य भेदाग्रहस्य कारणत्वकल्पनं न युक्तम् इति। न चैवं मिथ्याज्ञानकल्पने गौरवम् इदानीम् अतिरिक्तमिथ्या कारणतावत्सकलागौरवं चिन्ता मास्तु। अतिरिक्तं विशिष्टज्ञानं कल्पनीयं किल अतः अतिरिक्तविशिष्टज्ञानकल्पना प्रयुक्तगौरवमस्ति तस्य कः परिहारः इति चेत् तत्र वदति प्रमाणप्रवृत्तिसमये सिद्ध्यसिद्धिपराहतत्वेन तत्र लिखति तत् समीचीनमिति मन्ये। इदानीं विसंवादिप्रवृत्तिस्थले विशिष्टज्ञानं सिद्ध्यति वा न वा इति विकल्पः। यदि विशिष्टज्ञानं सिद्ध्यति तर्हि विशिष्टज्ञानस्य कल्पने गौरवमिति गौरवज्ञानं पश्चात् विशिष्टज्ञानस्य ध्यानान्तरकालिकम् इदं गौरवज्ञानं तद् उपजीविविरोधात् न प्रतिबन्धकम्। विशिष्टज्ञानमेव न सिद्ध्यति चेत् कुत्र गौरवज्ञानं भवति धर्मिणे एव अभावः। अतः उभयथापि इदं गौरवं न दोषाय इदं फलमुखगौरवम् इत्युच्यते। फलमुखगौरवं नाम फलं कार्यकारणभावग्रहः भवति। फलं कार्यकारणभावग्रहः तदधीनं गौरवज्ञानं न प्रतिबन्धकम्। अनन्तरकालीनं गौरवज्ञानं न प्रतिबन्धकम्। प्रमाणवतः तस्य न्यायत्वात् प्रमाणं नाम अन्वयव्यतिरेकप्रमाणं विशिष्टज्ञानसत्त्वे प्रवृत्तिः प्रभावे तद्भावः इति प्रमाणं वर्तते। तथा प्रमाणवतः विशिष्टज्ञानस्य कारणत्वमेव न्यायम्। एवञ्च सत्यरहितस्थले विशिष्टज्ञानं प्रवृत्तिं प्रति कारणम् इति सिद्धे सति विसंवादिप्रवृत्तिरपि विशिष्टज्ञानसाध्या न तु अन्यथाख्यातिसाध्या अग्रहसाध्या विशिष्टज्ञानसाध्या प्रवृत्तित्वात् सत्यप्रवृत्तिः। कृत्तकारणं विना अनुपपत्तेः अनन्यतासिद्धतया प्रवृत्त्या समानीते विशिष्टज्ञानफलात् तत्कारणं सदोषम् इन्द्रियाण्येव तदुक्तं न च अन्यथाख्यातो हेतुरस्ति तदभावोऽपि तत्प्रकारकज्ञाने हेतुरेव नास्ति इति शङ्का कृता। इदानीं हेतुरस्ति इति वदति। अन्यथाख्यातो कः हेतुः इत्युक्ते सदोषम् इन्द्रियाण्येव सदोषं निर्गतः इन्द्रियाद्येव दोषविशिष्टं दोषविशिष्टम् इन्द्रियाद्येव अन्यथाख्यातो हेतुः इति। कृत्तकारणं विना अनुपपत्तेः अन्यथासिद्धतया प्रवृत्त्या इदानीं प्रवृत्तिः जायते जायमाना तु प्रवृत्तिः कारणं विना नोपपद्यते। तत्र किं कारणमिति आलोचने सति विशिष्टज्ञानं कारणमिति सिद्धे पूर्वोक्त लाघववशात् तादृशविशिष्टज्ञानस्य किं कारणमिति आलोचने सदोषम् इन्द्रियादेव तत्र कारणम् इति सिद्ध्यते। सर्वतो बलवतीः अन्यथानुपपत्तिः कृत्तकारणं विना अनुपपत्त्या विशिष्टज्ञानं साध्यते। अन्यथानुपपत्तिः बलवती भवति। अन्यथानुपपत्त्या सिद्धं कारणं तु अस्माभिः तत्र अपलवितुं न शक्यते। इदानीं भेदाग्रहप्रवृत्तिं दूषयति। भेदाग्रहमात्रात् प्रवृत्तिर्न भवति विशिष्टज्ञानादेव प्रवृत्तिः इति उपपादयति। न च भेदाग्रहात् प्रवृत्ति उपपत्तिरपि न भवति।
विपरीतचतुष्के युगपत् प्रवृत्तिनिवृत्त्यापत्तेः इव रङ्गरचतयोः इमे रचितरङ्गे इति समूहानम्बरभ्रमः उदाहृतः युगपत् प्रवृत्तिनिवृत्तिः स्याताम् इति। इदानीं तु विपरीतचतुष्कं तत्र तु विपर्ययद्वयं रङ्गे रचितभ्रमः रचिते रङ्गभ्रमः इति अत्र तु विपर्ययचतुष्टयं किमिति चेत् रङ्गे रजते रङ्गं रङ्गे रजतं रजते रङ्गब्रह्मः रङ्गे रजतब्रह्मः तदनन्तरं रजते रजतभेदब्रह्मः रङ्गे रङ्गभेदब्रह्मः इति विपर्ययचतुष्टयम् एतत् सर्वं समूहानुगुणं इदम् इमे रङ्गरजते इदं नरङ्गम् इदं नरजतम् इति विपरीतचतुष्के युगवत् प्रवृत्तिनिवृत्त्यापत्तेः मया लिखितं तदेव पठामि। तत्र रङ्गे रजतभ्रमजनकदोषवशेन रङ्गे रजतभेद अग्रहस्य प्रवृत्तिकारणस्य रङ्गे रजतभ्रमजनकदोषवशेन रङ्गे रजतभेदाग्रहः वर्तते प्रवृत्तिकारणस्य रङ्गे रङ्गभेदग्रहे अन्यथाख्यातिस्वीकारात्या रङ्गे रङ्गभेदाग्रहस्य निवृत्तिकारणस्य सत्त्वात् रङ्गे एकक्षणे प्रवृत्तिनिवृत्तिः स्याताम्। एवं रजते रङ्गभ्रमजनकदोषवशात् रङ्गभेदाग्रहस्य निवृत्तिकारणस्य रजते रजतभेदग्रहस्वीकारे अन्यथाख्यात्यावत्या रजतभेदाग्रहस्य प्रवृत्तिकारणस्य च सत्त्वेन रजते युगपत् प्रवृत्तिनिवृत्तिः स्याताम्। तद्वदेव रजते नरजतम् इत्यत्रापि एवमेव उपपादनीयम्। एवं रीत्या युगपते प्रवृत्तिनिवृत्तिः स्याताम्। विपरीतचतुष्के इति किमर्थम् उक्तं विपरीतद्वयमित्येव किमर्थम् उक्तम् अयं भवति अत्र न च तथापि अरजतरजतयोः इमे रजतारजते इति विपरीतद्विगस्य कुतः परित्यागः तत्रापि अगृहीतासन्दर्भस्य रजतभेदस्य अगृहीतासन्दर्भस्य अरजतभेदस्य रजतत्वस्य ग्रहसत्त्वेन इष्टापत्यसम्भवादिवाच्यं அது சொல்ல भेदज्ञानपर्यन्तानुदानं व्यर्थं रजतं रजतभिन्नं रङ्गं रङ्गभिन्नम् इति मास्तु इमे रङ्गरजते इति विपरीतद्विगेपि उक्तरीत्या अतिप्रसङ्गसाम्राज्यादिति वाच्यं तत्र कदाचित् इष्टापत्तेः सम्भवः विपरीतद्विगे भवतु अन्यथाख्यातिर्भवतु इति कदाचित् वदेत् तदर्थमेव एवं कृतम् न च अत्रापि इष्टापत्तिः इति वाच्यम् अत्र अनुभवविरोधात् इति मणिकारस्य अभिप्रायः अत्र तु अस्मिन् व्याख्याने किञ्चित् अन्यथा लिखितमस्ति यद्यपि इमे रङ्गरजते इत्येतावतैव स्वतन्त्र उभयभेद अग्रहात् तन्मते प्रवृत्तिनिवृत्त्यापत्तिः तथापि प्रत्येकं तवापि रङ्गं रजतं वेति संशयः स्यात् इति परोक्त अतिप्रसङ्गनिरासाय चतुष्कपर्यन्तम् तवापि रङ्गं रजतं वेति संशयः स्यात् भेदाग्रहद्वयमस्ति युगपद्भेदाग्रहद्वयमस्ति विरुद्ध अनेकभेदाग्रहः संशयः इति अतः संशयः स्यात् इति परोक्त अतिप्रसङ्गनिरासाय चतुष्कपर्यन्तम् इति अत्र व्याख्यातारः शिखामणिकाराः लिखन्ति ननु रङ्गरजतयोः इमे रजतरङ्गे नेमे रजतरङ्गे इति समूहालम्बनप्रमास्थले भेदग्रहसत्वात् न प्रवृत्त्यादिप्रसङ्गः
इमे रजतरंगे नेमे स्फटिकशुक्ति इति तद्विषय समूहालंबनं भ्रमे भेदाग्रहसत्वात् तत्प्रसंगश्चेत् तर्हि न्यायमतेपि संशयप्रसंगो दुर्वार इत्यदाह रजतेति इति प्रकाशं व्याचष्टे चतुष्कपर्यन्तमिति रंगभेद रजतभेद घटित चतुष्कपर्यन्तमित्यर्थः वस्तुतः चतुष्कपर्यन्तम् अयुक्तमिति प्रकाशकारः अन्यथा पूर्वनिरुक्त स्वातंत्र्याभावादेव प्रवृत्त्यादि योगबद्ध अनुपपत्तिः संशयजनक दोषविशेषाभावेन संशयापत्तिर्वा न इति प्रकाशकारः अभिप्राय विपरीतद्वयेपि दोषः वक्तुं शक्यते विपरीतचतुष्केपि युगपते प्रवृत्तिनिवृत्तिः स्याताम् अतः भेदाग्रहस्य तत्र निवर्तकत्वं वा प्रवर्तकत्वं वा न भवति इति न च तत्र मानाभावः तत्र नाम एतादृश समूहानुमन पूर्वं पृष्टं तत् पूर्वपक्षिणा पृष्टं इमे रङ्गरहिते इति सत्यज्ञानवत् सत्यज्ञानं समूहम् अङ्गीक्रियते तद्वत् रजतरङ्गयोः प्रत्येकभ्रमसामग्र्योः एकदा सत्त्वेन तादृशभ्रमोत्पत्तेः आनुभविकत्वात् अन्यथा यदि समूहानम्बरभ्रमः नाङ्गीक्रियते तर्हि समूहानम्बर यथार्थज्ञानमपि नाङ्गीक्रियते मास्तु समूहानम्बर यथार्थज्ञानमपि मास्तु इति चेत् तर्हि द्वित्वाद्यप्रत्यक्षः वर्तते अयमेकः अयमेकः इति अनेक एकत्वावगाहि समूहानम्बरज्ञानस्यैव हितोत्पत्तिं इति हेतुत्वात् सः समूहानम्बरम् अङ्गीकरणीयमेव इमे रङ्गरहिते इति शब्दाभासात् एवंविध भ्रमसम्भवात् च एतादृश भ्रमः भवितुमर्हति इमे रङ्गरहिते इति कस्य शब्दं प्रयुङ्क्ते शब्द आभासः रजतमुद्दिश्य रङ्गशब्दं रङ्गमुद्दिश्य रङ्गशब्दं च युगपत् प्रयुङ्क्ते तज्ज्ञानात् समूहानम्बरभ्रमः अवश्यं सम्भवत्येव मम दोषमहिम्ना रजतरङ्गयोः रजतरङ्गभेदग्रहसत्वात् अनिदाख्यादिवादिनां मते रजते रजतभेदः रङ्गे रङ्गभेदग्रहश्च वर्तते इति कृत्वा संशयः भवति तत्र इल्लिया तत् तव च एकत्र स्वतन्त्रो भेदाग्रहः प्रत्येकं रङ्गं रजतं वा इति संशयः स्यात् उभयत्रापि भेदाग्रहसत्वात् समयः आसीत् वा समयः आसीत्